Page number 212. Balakaha, balakau, balakaha, balaka, balakau, balakaha, chatraha, chatrau, chatraha, chatra, chatrau, chatraha, sikshakaha, sikshakau, sikshakaha, sikshaka, sikshakau, sikshakaha, sevakaha, sevakau, sevakaha, sevaka, sevakau, sevakaha, sishyaha, sishyau, sishyaha, sishya, sishyau, शिष्याः बालिका बालिके बालिकाः बालिके बालिके बालिकाः महिला महिले महिलाः महिले महिले महिलाः शिक्षिका शिक्षिके शिक्षिकाः शिक्षिके शिक्षिके शिक्षिकाः छात्रा छात्रे छात्राः छात्रे छात्रे छात्राः गायिका गायिके गायिकाः गायिके गायिके गायिकाः भगिनी भगिन्यौ भगिन्यः भगिनी भगिन्यौ भगिन्यः देवी देव्यौ देव्यः देवी देव्यौ देव्यः नर्तकी नर्तक्यौ नर्तक्यः नर्तकी नर्तक्यौ नर्तक्यः पुत्री पुत्र्यौ पुत्र्यः पुत्री पुत्र्यौ पुत्र्यः जननी जनन्यौ जनन्यः जननी जनन्यौ जनन्यः मित्रं मित्रे मित्राणि मित्र मित्रे मित्राणि पुत्रौ युवां पठतं शिष्यौ युवां पाठं लिखतं बालिके युवां श्लोकं वदतं महोदयौ भवन्तौ उपविशताम् वत्से युवां खादतं बहुवचने अध्यापिकाः भवत्यः पाठयन्तु छात्राः यूयं मा क्रीडत बालिकाः यूयं गृहपाठं लिखत भगिन्यः भवत्यः आगच्छन्तु जनाः भवन्तः चित्रं पश्यन्तु। ॐ तत्सत्।